अथ श्रीराहुस्तोत्रम्। काश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरम् स्तवम् सर्वरोगप्रशमनम् विषभीतिहरम् परम् सर्वसम्पत्करम् चैव गुह्यम् स्तोत्रमनुत्तमम् आदरेण प्रवक्ष्यामि सावधानाश्च शृण्वता राहुः सूर्यरिपुश्चैव विषज्वालाधृताननः सुधांशु वैरेश्यामात्मा विष्णुचक्राहितो बली भुजगेशस्तीक्ष्णदंष्ट्रः क्रूरकर्माग्रहाधिपः द्वादशैतानि नामानि नित्यम् यो नियतः पठेत् जप्त्वा तु प्रतिमाम् चैव शीशजाम् माषसुस्थिताम् नीलगन्धाक्षतैर्पुष्पैः भक्त्या सम्पूज्य यत्नतः वह्निमण्डलमानीय दूर्वान्नाज्याहुतिक्रमात् तन्मन्त्रेणैव जुहुयाद्यावदष्टोत्तरम् शतम् हुत्वा चैव तु यो नित्यम् प्रार्थयेद्ग्रहनायकम् राहो कराळवदन रविचन्द्रभयङ्करा तमोरूपनमस्तुभ्यम् प्रसादम् कुरु सर्वदा सम्प्रार्थ्यैवम् ग्रहेशम् तम् स्तोत्रम् यः प्रयतः पठेत् राहुप्रीतमनास्तस्य चाष्टमस्थानगोऽपि वा विषान्न जनिता भीतिर्महारोगस्त्वचिन्तितः सर्वान् कामानवाप्नोति नष्टराज्यमुपैति च इति तद्वचनम् श्रुत्वा स्तोत्रेणानेन सुम्रतः स्तुत्वा ग्रहेशम् स्वर्भान् सर्वान् कामानवाप्नुयात् एवम् पठेदनुदिनम् स्तवराजमेनम् राहुः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरखिलांश्च मनोरथार्थान् सम्प्राप्नुवन्ति विषमाश्च ग्रहाः प्रसन्नाः इति श्रीराहुस्तोत्रम्।